चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनम् रजताद्रिशृङ्गनिकेतनम् शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्दपुरत्रयम् त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् भाललोचनजातपावकदग्धमन्मथ विग्रहम् भस्मदिग्धकलेभरम् भवनाशनम् भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः पङ्कजासनपद्मलोचनपूजिताङ्ग्रिसरोरुरुरुहम् देवसिन्धुतरङ्गशिखरसिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसखम्भगाक्षहरम्भुजङ्गविभूषणम् शैलराजसुता परिष्कृतचारुवामकलेबरम् क्षेलनीलगलम् परश्वधारिणम् मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलम् वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं का शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भोक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारुणभूहुताशनसोमपानिखिलाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनम् पुनरेव पालन तत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशम् गणनाथ यूथसमन्वितम् चन्द्रशेखरमाश्रये मम किम् करिष्यति वै यमः मृत्युभीतमृकण्डुसूनुकृतस्तवम् शिवसन्निधौ यत्र कुत्र च यः पटेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पद मा मादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः इति श्रीमार्कण्डेयकृत श्रीचन्द्रशेखराष्टकं सम्पूर्णम्